श्री गुरुभ्यो नमः। ಶ್ರೀಮನ್ನಾರಾಯಣೀಯಂ 86ನೇ ದಶಕ, ಸಾಲ್ವಾದಿಗಳ ವಧೆ, ಮಹಾಭಾರತದ ಯುದ್ಧ. ಸಾಲ್ವೋ ಭೈಷ್ಮೀ ವಿವಾಹೇ ಯದುಬಲ ವಿಜಿತಶ್ಚಂದ್ರಚೂಡಾದ್ವಿಮಾನಂ ವಿಂದನ್ ಸೌಭಂ ಸಮಾಯೇ ತ್ವಯಿ ವಸತಿ ಕುರುಂ ಸ್ವತ್ಪುರೀಮಭ್ಯಭಾಂಕ್ಷೀತ್ ಪ್ರದ್ಯುಮ್ನಸ್ತನ್ನಿರುಂಧನ್ನಿಖಿಲಯದುಭಟೈರ್ನ್ಯಗ್ರಹೀದುಗ್ರವೀರ್ಯಂ ತಸ್ಯಾಮಾತ್ಯಂದ್ಯುಮಂತಂ ವ್ಯಜನಿ ಚ ಸಮರಃ ಸಪ್ತವಿಂಶತ್ಯಾಂತಂ ತಾವತ್ತ್ವಂ ರಾಮಶಾಲೀ ತ್ವರಿತಮುಪಗತಃ ಖಂಡಿತಪ್ರಾಯಸೈನ್ಯಂ ಸೌಭೇಶಂತನ್ಯರುಂಧಾಃ ಸ ಚ ಕಿಲ ಗದಯಾ ಶಾಂಗಮಭ್ರಂಶಯತ್ ತೇ ಮಾಯಾತಾತಂ ವ್ಯಹಿಂಸೀದಪಿ ತವ ಪುರತಸ್ತ್ವತ್ವಯಾಪಿ ಕ್ಷಣಾರ್ಧಂ ನಾಜ್ಞಾಯೀತ್ಯಾಹುರೇಕೆ ತದಿದಮವಮತಂ ವ್ಯಾಸ ಏವನ್ಯಷೇಧೀತ್ क्षिप्त्वा ಸೌಭಂಗದ ಚೂರ್ಣಿತಮುದಕನಿಧೌ ಮಂಕ್ಷುಶಾಲ್ವೇಪಿ ಚಕ್ರೇಡೋತ್ಕೃತ್ತೆ ದಂತವಕ್ತ್ರಃ ಪ್ರಸಭಮಭಿಪತನ್ನಭ್ಯಮುಂಚದ್ಗದಾನ್ತೆ ಕೌಮೋದಕ್ಯಾಹತೋऽಸಾವಪಿ ಸುಕೃತನಿಧಿಶ್ಚೈದ್ಯವತ್ಪ್ರಾಪದೈಕ್ಯಂ ಸರ್ವೇಷಾಮೇಷ ಪೂರ್ವಂ ತ್ವಯಿ ಧೃತಮನಸಾಂ ಮೋಕ್ಷಣಾರ್ಥೋऽವತಾರಃ त्वय्या यातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताश्चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वांशजमुनिचकितद्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृथास्तृप्तिमन्तं वनान्ते युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत्पाण्डवार्थम् भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा गतो भूः जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुगाते दयालुं खिन्नन्तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा कोवत्यः कोऽत्र हन्ता तदिह वधभियं प्रोज्यमय्यर्पितात्मा धर्म्यै युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम् भक्तोत्तं सेथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्यवनिहृदयुतं प्राप्तसादे च पार्थे निःशस्त्रत्वत्प्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तन्नतशिरसमथो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरितं वैष्णवास्त्रम् वक्षस्याद्धत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजम् नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिम् तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयक्रुधतसुतं तत्पदे कल्पयित्वा। यज्ञग्नं वल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। संसुप्तद्रौपदेयक्षपणहतधियन् द्रौणिमेत्य त्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाश्च कृपाणिर्विभो त्वम्। धर्मौघं धर्मसूनोरभिदधदखिलं चन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययो निष्कलब्रह्मभूयम्। संयाज्याथाश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामम् सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। श्रीकृष्णार्पणमस्तु।